ॐ गण गणपतये नमः। एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्यानानाविधा दुष्टाः साधु देवद्रुमः खलाः। अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूर्वाहनममुं षड्बाहुकं सिद्धिदम्। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायक शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने बालचन्द्रस्तु गजास्यस्त्योष्ठ पल्लवौ। जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः। स्कन्धौ पातु गजस्कन्धः। स्तने विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महा। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान्। एकदन्तो महाबुद्धि पादो गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहुपाणि आशा प्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तो ऋणाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूमकेतुः सदावतु। आमोदस्त्वग्लतः पातु प्रमोद पृष्ठतोऽवतु। प्राचां रक्षतु बुद्धिश् आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैदत्यां तु गणेश्वरः। प्रतीचां विघ्नहर्ता व्यात्वा यव्यां गजकर्णकः। कौबेर्यां निधिपः पायादिशान्या विषनन्दनः। दिवाव्यादिकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत्। राक्षसासुरवेतालग्रह भूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति। ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम्। इव पुर्धनं च धान्यं च गृहं दाराः सुतान् सखी। सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखितेदं यः कण्ठे धारयेत् सुधि। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसार्तनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि। सप्तवारं जतेदेतद्दनानामेकविंशतिः। तत्फलमवाप्नोति साधकोऽत्र संशयः। 21वारं च पठेत् तावद्दिनानि यः। कारागृहगतं सद्यो राज्ञावध्यं च मोचयो। राजदर्शनवेलायां पठेदेतत् त्रिवारतः। स राजानं वशं नीत्वा प्रकृतिश्च सभाञ्जयेत्। इदं गणेशकवचं कश्यपेन सविरितम्
मुद्गलाय च ते नाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेताल दैत्यदानवं सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्यानानाविधा दुष्टाः साधु देवद्रुमः खलाः अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूर्वाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायक शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठ पल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो ऋणाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतुः सदावतु आमोदस्त्वग्लतः पातु प्रमोदः पृष्ठतोऽवतु प्राचां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैदत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्यात्वायव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्या विषनन्दनः दिवाव्यादिकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दाराः सुतान् सखी सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वां विकटोऽवतु भूर्जपत्रे लिखितेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्ष पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसार्तनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सत्तवारं जतेदे तद्दनानामेकविंशतिः तत्फलमवाप्नोति साधकोऽत्र संशयः
एकविंशतिवारं च पठेत् तावत् दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयो राजदर्शनवेलायां पठेदेतत् त्रिवारतः स राजानं वशं नीत्वा प्रभृतिश्च सभाञ्जयेत् इदं गणेशकवचमुकश्यपेन साविरितं मुद्गलाय च पेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेताल दैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्यानानाविधा दुष्टाः साधु देवद्रुमः खलाः अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूर्वाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायक शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठ पल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो ऋणाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतुः सदावतु आमोदस्त्वग्लतः पातु प्रमोद पृष्ठतोऽवतु प्राचां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैदत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्यात्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्या विषनन्दनः दिवाव्यादिकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दाराः सुतान् सखी सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वां विकटोऽवतु भूर्जपत्रे लिखितेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्ष पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसार्तनुर्भवेत् यत्राकाने पठेद्यस्तु निर्वि
लभे युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सत्तवारं जतेदे तद्दनानामेकविंशतिः तत्फलमवाप्नोति साधकोऽत्र संशयः 21वारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोजयो राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रथितिश्च सभाञ्जयेत् इदं गणेशकवचं कश्यपेन साविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेताल दैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्यानानाविधा दुष्टाः साधु देवद्रुमः खलाः अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूर्वाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायक शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठ पल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धि पादो गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तो ऋणाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतुः सदावतु आमोदस्त्वग्लतः पातु प्रमोद पृष्ठतोऽवतु प्राचां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैदत्यान्तु गणेश्वरः प्रतीचां विघ्नहर्ता व्यात्वा यव्यां गजकर्णकः कौबेर्यां निधिपः पायादिशान्या विषनन्दनः दिवाव्यादिकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दाराः सुतान् सखी
सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखितेदं यः कण्ठे धारयेत् सुधि न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसार्तनुर्भवेत् यज्ञकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दनानामेकविंशतिः तत्फलमवाप्नोति साधकोऽत्र संशयः 21वारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोजयो राजदर्शनवेलायां पठेदेतत् त्रिवारतः स राजानं वशं नीत्वा प्रभृतिश्च सभाञ्जयेत् इदं गणेशकवचमुकश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्